सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। काचित् बालिका प्रतिदिनं देवालयं गत्वा मूर्तेः पुरतः स्थित्वा नेत्रे निमील्य हस्तौ संयोज्य किञ्चित् कालं यावत् वर्णमालां जपित्वा प्रणम्य बहिः निर्गच्छति स्म। कश्चन भक्तः प्रतिदिनं ताम् एवं कुर्वतीं दृष्ट्वा अचिन्तयत्, इयत्या श्रद्धया एषा किमर्थं वा वर्णमालां देवस्य पुरतः वदति इति। एवमेव 15 दिनानि अतीतानि। एकस्मिन् दिवसे सः बालिकायाः आगमनात् पूर्वम् एव स्वीयानि अन्यानि कार्याणि समाप्य प्रत्यागत्य बालिकायाः वर्णमालाजपसमाप्तिं प्रतीक्षितवान्। बालिका यदा नेत्रे उन्मील्य ततः गन्तुमुद्युक्ता तदा तस्याः शिरसि हस्तं संस्थाप्य सः पृष्टवान्, वत्से, त्वं नियततया आगत्य वर्णमालाजपं कृत्वा देवं प्रणम्य निर्गच्छसि। किमर्थम् एवं? सा उक्तवती, अहं प्रार्थनां करोमि। का प्रार्थना? त्वं तु वर्णमालां वदसि, किं वर्णमालाकथनं स्तोत्रायेत? मम तु वर्णमाला एव स्तोत्रं। तया उक्तं, वर्णमाला कथं वा स्तोत्रं भवेत्? केवलेन वर्णमालाकथनेन किं वा प्रयोजनम्? वर्णमाला अपि प्रार्थनायाः अङ्गम्। मम मातामही माम् उक्तवती, वर्णमालां तु त्वं जानासि एव, तामेव भगवतः पुरतः श्रद्धया पठ। गच्छता कालेन स्तोत्रं प्रार्थनां चापि त्वं ज्ञातुम् अर्हा भविष्यसि इति। सर्वाणि स्तोत्राणि प्रार्थनाः च एतैः वर्णैः एव निर्मितानि भवन्ति ननु? अतः अहं समग्रां वर्णमालां 5 वारं पठित्वा देवस्य प्रार्थनां करोमि। हे देव, प्रार्थनां तु न जानामि अहम्, अतः भवानेव एतेषु वर्णेषु निहितं मम प्रार्थनां स्वीकरोतु इति। भगवान् मम वर्णमालाप्रार्थनां स्वीकरोति एव इति उक्त्वा सा बालिका कूर्दमाना ततः निर्गतवती। प्रार्थनां स्तोत्राणि वा अजानत्याः अपि अस्याः भगवति श्रद्धा तु बलवती अस्ति इति चिन्तयन् सः भक्तः स्वकार्याय ततः निर्गतः।